ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇದು ಶ್ರೀ ಮಾರುತಿ ದೇವರು ಭೂಮಿಗೆ ಬಂದ ಪುಣ್ಯ ದಿನ. ಅಂದರೆ ಇಂದು ಶ್ರೀ ಮಾರುತಿ ಜಯಂತಿ. ಅಂಜನಿ ಮಾತೆ ತಮ್ಮ ಪುತ್ರರಿಗೆ ಮಾರುತಿ ಎಂದು ಹೆಸರು ಇಟ್ಟಿದ್ದರು. ಹಾಗಾಗಿ ನಾನು ಈ ದಿನವನ್ನು ಶ್ರೀ ಮಾರುತಿ ಜಯಂತಿ ಎಂದು ಕರೆಯುತ್ತಿದ್ದೇನೆ. ಇಂದು ನಾವು ಶ್ರೀ ಮಾರುತಿ ದೇವರ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ವಿಶೇಷ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ, ಭಯ ದೂರವಾಗುತ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಹಾಗೂ ಆರೋಗ್ಯ ಸಂರಕ್ಷಣೆಯು ಆಗುತ್ತದೆ. ಶ್ರೀ ಆಂಜನೇಯ ದೇವರ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಸೀತಾರಾಮ ದೇವರ ಮಂತ್ರದ ಜೊತೆ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಹಾಗಾಗಿ ಮೊದಲು ನಾವು 9 ಬಾರಿ ಶ್ರೀರಾಮದೇವರ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ನಂತರ ಶ್ರೀ ಮಾರುತಿ ದೇವರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಶ್ರದ್ಧೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ ನೀವು ಕೂಡ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ. ಹೃದ್ರೋಗವನ್ನು ತಡೆಗಟ್ಟಲು ಮನೆಮದ್ದೊಂದನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ತಿಳಿಸಿಕೊಡುತ್ತಿದ್ದೇವೆ. ಪ್ರತಿದಿನ ಒಂದು ಹಸಿ ಈರುಳ್ಳಿಯನ್ನು ಕಟ್ ಮಾಡಿ ಅದಕ್ಕೆ ಜೀರಿಗೆ ಪುಡಿ ಹಾಕಿ ಸೇವಿಸಿದರೆ ಹೃದ್ರೋಗಗಳು ಬರುವುದಿಲ್ಲ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಜೈ ಮಾರುತಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಶ್ರೀರಾಮ್ ಜೈ ರಾಮ್ ಜೈ ಜೈ ರಾಮ್, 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 ಶ್ರೀರಾಮ್ ಜೈ ರಾಮ್ ಜೈ ಜೈ ರಾಮ್. ಪ್ರತಾಪವಜ್ರದೇಹಾಯ ಅಂಜನೀಗರ್ಭಸಂಭೂತಾಯ ಪ್ರಕಟವಿಕ್ರಮವೀರದೈತ್ಯದಾನವಾಕ್ಷರಕ್ಷೋಗಣಗ್ರಹಬಂಧನಾಯ, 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 ಪ್ರತಾಪವಜ್ರದೇಹಾಯ ಅಂಜನೀಗರ್ಭಸಂಭೂತಾಯ ಪ್ರಕಟವಿಕ್ರಮವೀರದೈತ್ಯದಾನವಾಕ್ಷರಕ್ಷೋಗಣಗ್ರಹಬಂಧನಾಯ. प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय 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 प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय। प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय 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 प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय। प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय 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 प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय। प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय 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 प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय। प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय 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 प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय। प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवाक्षरक्षोगणग्रहबन्धनाय।